ସତ ମିଛ ଦୁନିଆରେ ମା ତୋ ପଣତ ଧରି ଚାଲୁଛି ମୁଁ ବାଟ ମୋର, ପଡ଼ିଗଲେ ନବୁ ଧରି। ତୋ ପାଦ ତଳେ ମୋ ଠିକଣା, ତୁ କୋଉ ଦେବତାର ପାଉଣା, ତତେ କେମିତି ମୁଁ ଭୁଲିଯିବି? ମାଲୋ ମା, ମାଲୋ ମା, ମାଲୋ ମା, ତୋ ପୁଅ ହେଇ ମୁଁ। ମା, ମା କୃପାମୟୀ ଜଗଜ୍ଜନନୀ ମାଂ ଅଭୟ ବରଦାୟିନୀ ସର୍ବେଷାଂ ମଙ୍ଗଳଂ କୁରୁତ। ଜଗତର କଲ୍ୟାଣ କର ମା, ଜଗତର କଲ୍ୟାଣ କର। ସକଳ ବିଦ୍ୟାର୍ଥିନାଂ ସକଳ ବିଦ୍ୟା ପ୍ରାପ୍ତି କୁରୁ। ସକଳ କର୍ମାର୍ଥିନାଂ ସକଳ କର୍ମଂ ପ୍ରାପ୍ତି କୁରୁ। ସକଳ ରୋଗାର୍ଥିନାଂ ଆରୋଗ୍ୟಂ କୁରୁତଃ। ସର୍ବାରିଷ୍ଟକ୍ଷୟଂ କୁରୁତ ମାଂ, ସର୍ବାରିଷ୍ଟକ୍ଷୟଂ କୁରୁତଃ। ହେ ମା ଭଗବତୀ ଜଗଜ୍ଜନନୀ ମାଂ ଅଭୟବରଦାୟିନୀ। त्वम् उत्तिष्ठ पुरुषे किं सवीसि भयमे समुपस्थितं। यदि शक्यम् अशक्यं दुं दुर्गे भगवती शमय स्वाहा। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे चण्डिकायै नमो नमः। मां अभयवरदायिनि मां सर्वेषां मङ्गलं कुरुत मां, सर्वेषां मङ्गलं कुरुतः। जगतर कल्याण कर मां। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे चण्डिकायै नमो नमः। मां कृपामयी मां जगज्जननि मां अभयवरदायिनि। चर्पन्ति चास्ति खण्डां प्रकटतररटा सेव्य सङ्घातमुग्रं कुर्बाणं प्रेतमध्ये कह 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 हास्यमुग्रं कुशाङ्गी नित्यो नृतो प्रजुगतां डमरुडिमिडिमा डिण्डिमां स्फालयन्ति पायन्न चण्डिके त्वं झमझमित झमां झम्पमानां भ्रमन्ति। मां चण्डिकायै नमो नमः। संघ सपरिवारेभ्यो नमो नमः। एतत् जगतर कल्याण कर मा, एतत् जगतर कल्याण कर, एतत् जगतर कल्याण कर। सकल विद्यार्थिनां सकल विद्या प्राप्तिं कुरुतः। सकल कर्मार्थिनां सकल कर्मं प्राप्ति कुरुतः। मां अभयवरदाय मां जगज्जननी मां।